कृत्कर्ता विश्वभावमहीधर अर्चिता प्रतिता प्राणः प्राणदो वा समानुजा अपां निधृतिष्ठान प्रमत्ता प्रतिष्ठिता स्कन्दा स्कन्धो धुर्यो वरदो वा युवाहन वासुदेवो बृहद्भानुरादिदेवो पुरन्दर अशोकस्तारणस्तारा सूरा सूरिजनेश्वरा अनुकोणा सदा वरदा पद्मी पद्मिनि भीक्षण पद्मनाभो रविन्दाक्ष पद्मगर्भा शरीरभृत्महृदयध्वं वृद्धात्मा महोत्सव गरुडध्वज अतुलः सर्वो भीमा समयज्ञो हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जय विक्सरो रोहितो मार्गो हीतुरुदामोदरासः महीधरो महाभागो वेगवान् पितासन उद्भवक्षोगुणो देवा श्रीगर्भः परमेश्वरा करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवा परर्धे परमः स्पुष्टा तुष्टा पुष्टा सुभीक्षण रामो विरामो विरजो मार्गो नीयो नयो नया धीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तम वैकुण्ठा पुरुषा प्राण प्राणदा प्रणवा प्रभो हिरण्यगर्भा शत्रुघ्नो व्याप्तो वायुरधोक्षजा विदुः सुदर्शनाकारः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिण विस्तारास्तावरस्थाणो प्रमाणं बीजमप्यमर्तो नर्तो महाकोशो महाभोगो महाधन अनिर्विण्यस्त विष्णो महामघा नक्षत्रणेव नक्षत्रे क्षमक्षम समीहन यज्ञ इद्यो महेज्यस्य कृतसत्रं सतां गते सर्वतरसि विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुब्रता सुमुखा सूक्ष्मा सुघोषा सुगता सुहृत्मनोहरो वितक्रोधो वीरबाहुर्विदारुण स्वापनः सुमसो व्यापी मेकात्मानेककर्मकृतवत्सलो वत्सलो वत्सीरत्नकरवो धनीश्वर धर्मकृत् धर्मे सदसक्तरमक्षरमविज्ञाना सहस्रांसु विधाता कृतलक्षण गवस्तनेमि सत्त्वस्ता सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवहरिगुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातना शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिण सोमपो मृतपा सोमा पुरुषितपुरुषोत्तमा विनयो जयः सत्यसन्तो दासारः सात्वतां पदे जीवो विनयिता साक्षी मुकुन्दो विक्रमा अम्भो निधृणन्तात्मा महोपति संयुक्तका अजो महाभ्या स्वाभाव्योजिता मित्रः प्रमोदना आनन्दो नन्दनो नन्दः सत्यधर्मात्र विक्रमा बहिर्जीकपिलाचार्य कृतज्ञो मेदिनीपदी त्रिपदस्त्रिपसा दक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दासैणा कनकाङ्गदी गुह्यो कबीरो गहनगुप्तश्च क्रगदाधर वेदाः स्वाङ्गोचितः कृष्णो दृढः सङ्करसणोचिता वर्णो वारणो वृक्षा पुष्कराक्षो महामना भगवान् भगः नन्दी वनमाली हलायुधा आदित्यो ज्योतिरादित्य सहस्रोर्गति सत्तम सुधनमाखण्ड परसुर्दारुणो द्रवणप्रदाति विस्पृक्सरपति व्यासो वाचस्पतिरयोनिजः त्रसामा सामगः सामान्रमाणं भीषसं विसक्सन्यासकृच्छमा शान्तो निष्ठा शान्तिपरायणं सुभाङ्गा शान्तिता सृष्टा कुमुदा कोलेस्यः गोहितो गोपतिरगोप्ता प्रसभाक्षो प्रसप्रिया अनिर्वर्तिनिवृत्तात्मा संक्षेप्ताक्षेम कृत्स्यवा श्रीवत्सवत्स श्रीवासा श्रीपदी श्रीमताम्बर श्रीधः श्रीसा श्रीनिवास श्रीनिधि श्रीविभावना श्रीधरा श्रीकरा श्रेया श्रीमान् लोकात्रिया श्रिया स्वत्सः सङ्गः सदानन्दो नन्दिर्ज्योतिगणेशराभिजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतः चक्षुरनीसा सा सुदृश्य भूषयो भूषणो भूतिर्विशोकासो वनासनः अर्चिसमानार्चिता कुम्भो विशुद्धात्मा विशोधना निरुद्धो प्रधृता प्रद्युम्नो विक्रमः कारणेमिनिः वीरः सौरिः सूरधनेशनाथलोकात्मा त्रिलोकेशा केशवा केशया हरि कामदेवः कामपालः कामी कान्तः कृतागमा अनिर्देशवपुर्विष्णुर्वीरुणन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत ब्रह्म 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 विवर्धना ब्रह्मविद् ब्राह्मणो ब्रह्मे।